अथ पञ्चदशोऽध्यायः। सूत उवाच। सूत उवाच। सूत उवाच। एवं कृष्णसखः कृष्णो। एवं कृष्णसखः कृष्णो। एवं कृष्णसखः कृष्णो भ्रात्रा राज्ञा विकल्पितः। भ्रात्रा राज्ञा विकल्पितः। भ्रात्रा राज्ञा विकल्पितः। नानाशङ्कास्पदं रूपम्। नानाशङ्कास्पदं रूपम्। नानाशङ्कास्पदं रूपम्। कृष्णविश्लेषकर्षितः। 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 शोकेन शुष्यद्वदन। शोकेन शुष्यद्वदन। शोकेन शुष्यद्वदन। हृत्सरोजोहतप्रभः। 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 विभुं तमेवानुध्यायन्। विभुं तमेवानुध्यायन्। विभुं तमेवानुध्यायन्। नाशक्नोत् प्रतिभाषितुम्। नाशक्नोत् प्रतिभाषितुम्। नाशक्नोत् प्रतिभाषितुम्। कृच्छ्रेण संस्तभ्य शुचः। कृच्छ्रेण संस्तभ्य शुचः। कृच्छ्रेण संस्तभ्य शुचः। पाणिना मृज्य नेत्रयोः। पाणिना मृज्य नेत्रयोः। पाणिना मृज्य नेत्रयोः। परोक्षेण समुन्नद्ध। परोक्षेण समुन्नद्ध। परोक्षेण समुन्नद्ध। प्रणय उत्कण्ठ्यकातरः। प्रणय उत्कण्ठ्यकातरः। प्रणय उत्कण्ठ्यकातरः। सख्यं मैत्रीं सौहृदं च। सख्यं मैत्रीं सौहृदं च। सख्यं मैत्रीं सौहृदं च। सारथ्यादिषु संस्मरन्। सारथ्यादिषु संस्मरन्। सारथ्यादिषु संस्मरन्। नृपम् अग्रजमित्याह। नृपम् अग्रजमित्याह। नृपम् अग्रजमित्याह। बाष्पगद्गदया गिरा। बाष्पगद्गदया गिरा। बाष्पगद्गदया गिरा। अर्जुन उवाच। अर्जुन उवाच। अर्जुन उवाच। वञ्चितोऽहं महाराज। वञ्चितोऽहं महाराज। वञ्चितोऽहं महाराज। हरिणा बन्धुरूपिणा। हरिणा बन्धुरूपिणा। हरिणा बन्धुरूपिणा। येन मेऽपहृतं तेजो। येन मेऽपहृतं तेजो। येन मेऽपहृतं तेजो। देवविस्मापनं महत्। देवविस्मापनं महत्। देवविस्मापनं महत्। यस्य क्षणवियोगेन। यस्य क्षणवियोगेन। यस्य क्षणवियोगेन। लोको ह्यप्रियदर्शनः। लोको ह्यप्रियदर्शनः। लोको ह्यप्रियदर्शनः। उक्तेन रहितो ह्येष। उक्तेन रहितो ह्येष। उक्तेन रहितो ह्येष। मृतकः प्रोच्यते यथा। मृतकः प्रोच्यते यथा। मृतकः प्रोच्यते यथा। यत्संश्रयात् द्रुपदगेहमुपागतानाम्। यत्संश्रयात् द्रुपदगेहमुपागतानाम्। यत्संश्रयात् द्रुपदगेहमुपागतानाम्। राज्ञां स्वयंवरमुखे स्मरदुर्मदानाम्। राज्ञां स्वयंवरमुखे स्मरदुर्मदानाम्। राज्ञां स्वयंवरमुखे स्मरदुर्मदानाम्। तेजोहृतं खलु मया विहतश्च मत्स्यः। तेजोहृतं खलु मया विहतश्च मत्स्यः। तेजोहृतं खलु मया विहतश्च मत्स्यः। सज्जीकृतेन धनुषाधिगता च कृष्णा। सज्जीकृतेन धनुषाधिगता च कृष्णा। सज्जीकृतेन धनुषाधिगता च कृष्णा। यत्सन्निधावहमुखाण्डवमग्नयेदाम्। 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 इन्द्रं च सामरगणं तरसा विजित्य। इन्द्रं च सामरगणं तरसा विजित्य। इन्द्रं च सामरगणं तरसा विजित्य। लब्धा सभामय कृताद्भुत। शिल्पमाया लब्धा सभामय कृताद्भुत शिल्पमाया लब्धा सभामय कृताद्भुत शिल्पमाया दिग्भ्यो हरन् नृपतयो दिग्भ्यो हरन् नृपतयो दिग्भ्यो हरन् नृपतयो बलिमद्वरेते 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 यत्तेजसा नृपशिरोऽङ्घ्रिमहन्मखार्ते यत्तेजसा नृपशिरोऽङ्घ्रिमहन्मखार्ते यत्तेजसा नृपशिरोऽङ्घ्रिमहन्मखार्ते आर्योऽनुजस्तव गजायुत सत्त्ववीर्यः आर्योऽनुजस्तव गजायुत सत्त्ववीर्यः आर्योऽनुजस्तव गजायुत सत्त्ववीर्यः तेनाहृताः प्रमथनाथमखाय भूपा तेनाहृताः प्रमथनाथमखाय भूपा तेनाहृताः प्रमथनाथमखाय भूपा यन्मोचितास्तदनयन् बलिमद्वरेते यन्मोचितास्तदनयन् बलिमद्वरेते यन्मोचितास्तदनयन् बलिमद्वरेते पत्न्याः तवाधिमकक्लृप्तमहाभिषेक पत्न्याः तवाधिमकक्लृप्तमहाभिषेक पत्न्याः तवाधिमकक्लृप्तमहाभिषेक श्लाघिष्टचारुकवरम् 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 कितवैः सभायाम् कितवैः सभायाम् कितवैः सभायाम् स्पृष्टम् विकीर्य पदयोः पतिताश्रुमुख्या स्पृष्टम् विकीर्य पदयोः पतिताश्रुमुख्या स्पृष्टम् विकीर्य पदयोः पतिताश्रुमुख्या यस्तत्स्त्रियो कृतहतेश विमुक्तकेशाः यस्तत्स्त्रियो कृतहतेश विमुक्तकेशाः यस्तत्स्त्रियो कृतहतेश विमुक्तकेशाः यो नो जुगोपवनमेत्य दुरन्तकृच्छ्रात् यो नो जुगोपवनमेत्य दुरन्तकृच्छ्रात् यो नो जुगोपवनमेत्य दुरन्तकृच्छ्रात् दुर्वाससोरिरचितात् अयुताग्रभुग्यः दुर्वाससोरिरचितात् अयुताग्रभुग्यः दुर्वाससोरिरचितात् अयुताग्रभुग्यः शाकान्नशिष्टम् उपयुज्य यतस्त्रिलोकीम् शाकान्नशिष्टम् उपयुज्य यतस्त्रिलोकीम् शाकान्नशिष्टम् उपयुज्य यतस्त्रिलोकीम् तृप्ताममंस्तः सलिले विनिमग्नसङ्गः तृप्ताममंस्तः सलिले विनिमग्नसङ्गः तृप्ताममंस्तः सलिले विनिमग्नसङ्गः यत्तेजसाद भगवान् युधिशूलपाणिः यत्तेजसाद भगवान् युधिशूलपाणिः यत्तेजसाद भगवान् युधिशूलपाणिः विस्मापितः स गिरिजोऽस्त्रमदान्निजं मे विस्मापितः स गिरिजोऽस्त्रमदान्निजं मे विस्मापितः स गिरिजोऽस्त्रमदान्निजं मे अन्येऽपि चाहममुनैव कलेवरेण अन्येऽपि चाहममुनैव कलेवरेण अन्येऽपि चाहममुनैव कलेवरेण प्राप्तो महेन्द्रभवने महदासनार्धम् प्राप्तो महेन्द्रभवने महदासनार्धम् प्राप्तो महेन्द्रभवने महदासनार्धम् तत्रैव मे विहरतो भुजदण्डयुग्मम् तत्रैव मे विहरतो भुजदण्डयुग्मम् तत्रैव मे विहरतो भुजदण्डयुग्मम् गाण्डीवलक्षणम् अरातिवधाय देवाः गाण्डीवलक्षणम् अरातिवधाय देवाः गाण्डीवलक्षणम् अरातिवधाय देवाः सेन्द्राश्रिता यदनुभावितमाजमीढ सेन्द्राश्रिता यदनुभावितमाजमीढ सेन्द्राश्रिता यदनुभावितमाजमीढ तेनाहमद्य मुषितः पुरुषेण भूम्ना तेनाहमद्य मुषितः पुरुषेण भूम्ना। तेनाहमद्य मुषितः पुरुषेण भूम्ना। यद्बान्धवः कुरु बलाब्धिमनन्तपारम्। यद्बान्धवः कुरु बलाब्धिमनन्तपारम्। यद्बान्धवः कुरु बलाब्धिमनन्तपारम्। एको रथेन ततरेऽहम् अतार्यसत्त्वम्। एको रथेन ततरेऽहम् अतार्यसत्त्वम्। एको रथेन ततरेऽहम् अतार्यसत्त्वम्। प्रत्याहृतम् बहुधनम् च मया परेषाम्। प्रत्याहृतम् बहुधनम् च मया परेषाम्। प्रत्याहृतम् बहुधनम् च मया परेषाम्। तेजास्पदम् मणिमयम् च हृतम् शिरोभ्यः। तेजास्पदम् मणिमयम् च हृतम् शिरोभ्यः। तेजास्पदम् मणिमयम् च हृतम् शिरोभ्यः। यो भीष्मकर्णगुरुशल्यचमूष्वदभ्र। यो भीष्मकर्णगुरुशल्यचमूष्वदभ्र। यो भीष्मकर्णगुरुशल्यचमूष्वदभ्र। राजन्यवर्यरथमण्डलमण्डितासु। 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 अग्रेचरो मम विभो रथयूतपानाम्। अग्रेचरो मम विभो रथयूतपानाम्। अग्रेचरो मम विभो रथयूतपानाम्। आयुर्मनांसि च दृशा सह वोजार्चत्। आयुर्मनांसि च दृशा सह वोजार्चत्। आयुर्मनांसि च दृशा सह वोजार्चत्। यद्दोषुमा प्रणिहितम् गुरुभीष्मकर्ण। यद्दोषुमा प्रणिहितम् गुरुभीष्मकर्ण। यद्दोषुमा प्रणिहितम् गुरुभीष्मकर्ण। नप्तृत्रिगर्तशलसैन्धवबाल्लिकाद्यैः। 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 अस्त्राणि अमोघमहिमानि निरूपितानि। अस्त्राणि अमोघमहिमानि निरूपितानि। अस्त्राणि अमोघमहिमानि निरूपितानि। नोपस्पृशुर्नृहरिदासमिवासुराणि। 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 सौत्ये वृतः कुमतिनात्मदैश्वरो मे। सौत्ये वृतः कुमतिनात्मदैश्वरो मे। सौत्ये वृतः कुमतिनात्मदैश्वरो मे। यत्पादपद्मम् अभवाय भजन्ति भव्याः। यत्पादपद्मम् अभवाय भजन्ति भव्याः। यत्पादपद्मम् अभवाय भजन्ति भव्याः। माम् श्रान्तवाहमरयो रथिनो भुविष्टम्। माम् श्रान्तवाहमरयो रथिनो भुविष्टम्। माम् श्रान्तवाहमरयो रथिनो भुविष्टम्। न प्राहरन् यदनुभावनिरस्तचित्ताः। न प्राहरन् यदनुभावनिरस्तचित्ताः। न प्राहरन् यदनुभावनिरस्तचित्ताः। नर्माणि उदाररुचिरस्मितशोभितानि। नर्माणि उदाररुचिरस्मितशोभितानि। नर्माणि उदाररुचिरस्मितशोभितानि। हे पार्थ हेऽर्जुन सखे कुरु नन्दनेति। हे पार्थ हेऽर्जुन सखे कुरु नन्दनेति। हे पार्थ हेऽर्जुन सखे कुरु नन्दनेति। सञ्जल्पितानि नरदेव हृदि स्पृशानि। सञ्जल्पितानि नरदेव हृदि स्पृशानि। सञ्जल्पितानि नरदेव हृदि स्पृशानि। स्मर्तुर्लुटन्ति हृदयम् मम माधवस्य। स्मर्तुर्लुटन्ति हृदयम् मम माधवस्य। स्मर्तुर्लुटन्ति हृदयम् मम माधवस्य। शय्यासनाटनविकत्तनभोजनादिषु। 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 ऐक्याद्वयस्य ऋतवानिति विप्रलब्धः। ऐक्याद्वयस्य ऋतवानिति विप्रलब्धः। ऐक्याद्वयस्य ऋतवानिति विप्रलब्धः। सख्युः सखेव पितृवत् तनयस्य सर्वम्। सख्युः सखेव पितृवत् तनयस्य सर्वम्। सख्युः सखेव पितृवत् तनयस्य सर्वम्। सेहे महान् महितया कुमतेरघं मे। सेहे महान् महितया कुमतेरघं मे। सेहे महान् महितया कुमतेरघं मे। सोऽहं नृपेन्द्ररहितः पुरुषोत्तमेन। सोऽहं नृपेन्द्ररहितः पुरुषोत्तमेन। सोऽहं नृपेन्द्ररहितः पुरुषोत्तमेन। सख्या प्रियेण सुहृदा हृदयेन शून्यः। सख्या प्रियेण सुहृदा हृदयेन शून्यः। सख्या प्रियेण सुहृदा हृदयेन शून्यः। अध्वन्युरुक्रम परिग्रहम् अङ्गरक्षन्। अध्वन्युरुक्रम परिग्रहम् अङ्गरक्षन्। अध्वन्युरुक्रम परिग्रहम् अङ्गरक्षन्। गोपैः असद्भिरबलेव विनिर्जितोऽस्मि। गोपैः असद्भिरबलेव विनिर्जितोऽस्मि। गोपैः असद्भिरबलेव विनिर्जितोऽस्मि। तद्वैदनुस्तैषवः सरतो हयास्ते। तद्वैदनुस्तैषवः सरतो हयास्ते। तद्वैदनुस्तैषवः सरतो हयास्ते। सोऽहं रथी नृपतयो यदा नमन्ति। सोऽहं रथी नृपतयो यदा नमन्ति। सोऽहं रथी नृपतयो यदा नमन्ति। सर्वं क्षणेन तदभूत् असरीशरिक्तम्। सर्वं क्षणेन तदभूत् असरीशरिक्तम्। सर्वं क्षणेन तदभूत् असरीशरिक्तम्। भस्मन्हुतं कुहकराद्दमिवोप्तमूष्याम्। भस्मन्हुतं कुहकराद्दमिवोप्तमूष्याम्। भस्मन्हुतं कुहकराद्दमिवोप्तमूष्याम्। राजंस्त्वयाभिपृष्टानां सुहृदां न सुहृत्पुरे। राजंस्त्वयाभिपृष्टानां सुहृदां न सुहृत्पुरे। राजंस्त्वयाभिपृष्टानां सुहृदां न सुहृत्पुरे। विप्रशापविमूढानां निघ्नतां मुष्टिभिर्मितः। विप्रशापविमूढानां निघ्नतां मुष्टिभिर्मितः। विप्रशापविमूढानां निघ्नतां मुष्टिभिर्मितः। वारुणीं मदिरां पीत्वा। वारुणीं मदिरां पीत्वा। वारुणीं मदिरां पीत्वा। मदोन्मथितचेतसां। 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 अजानताम् इवान्योन्यम्। अजानताम् इवान्योन्यम्। अजानताम् इवान्योन्यम्। चतुः पञ्चावशेषिताः। चतुः पञ्चावशेषिताः। चतुः पञ्चावशेषिताः। प्रायेणैतद्भगवत। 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 ईश्वरस्य विचेष्टितम्। ईश्वरस्य विचेष्टितम्। ईश्वरस्य विचेष्टितम्। मितो निघ्नन्ति भूतानि। मितो निघ्नन्ति भूतानि। मितो निघ्नन्ति भूतानि। भावयन्ति च यन्मितः। भावयन्ति च यन्मितः। भावयन्ति च यन्मितः। जलौकसां जले यद्वत्। जलौकसां जले यद्वत्। जलौकसां जले यद्वत्। महान्तोऽदन्त्यणीयसः। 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 दुर्बलान् बलिनो राजन्। दुर्बलान् बलिनो राजन्। दुर्बलान् बलिनो राजन्। महान्तो बलिनो मितः। महान्तो बलिनो मितः। महान्तो बलिनो मितः। एवं बलिष्ठैर्यदुभिः। एवं बलिष्ठैर्यदुभिः। एवं बलिष्ठैर्यदुभिः। महद्भिरितरान् विभुः। महद्भिरितरान् विभुः महद्भिरितरान् विभुः। यदून् यदुभिरन्योन्यम् यदून् यदुभिरन्योन्यम् यदून् यदुभिरन्योन्यम् भूभारान् सञ्जहारः भूभारान् सञ्जहारः भूभारान् सञ्जहारः। देशकालार्थयुक्तानि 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 हृत्तापोपशमानि च हृत्तापोपशमानि च हृत्तापोपशमानि च। हरन्ति स्मरतश्चित्तम् हरन्ति स्मरतश्चित्तम् हरन्ति स्मरतश्चित्तम् गोविन्दाभिहितानि मे सूत उवाच गोविन्दाभिहितानि मे सूत उवाच गोविन्दाभिहितानि मे सूत उवाच। एवं चिन्तयतो जिष्णोः एवं चिन्तयतो जिष्णोः एवं चिन्तयतो जिष्णोः कृष्णपादसरोरुहम् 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 सौहार्देनातिगाढेन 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 शान्तासीद्विमलामतिः शान्तासीद्विमलामतिः शान्तासीद्विमलामतिः। वासुदेवाङ्घ्र्यनुध्यान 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 परिबृंहितरंहसा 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 भक्त्या निर्मथिता शेष भक्त्या निर्मथिता शेष भक्त्या निर्मथिता शेष। कषायधिषणोऽर्जुनः कषायधिषणोऽर्जुनः कषायधिषणोऽर्जुनः। गीतम् भगवता ज्ञानम् गीतम् भगवता ज्ञानम् गीतम् भगवता ज्ञानम् यत्तत्सङ्ग्राममूर्धनि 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 कालकर्मतमोरुद्धम् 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 पुनरध्यगमद्विभुः पुनरध्यगमद्विभुः पुनरध्यगमद्विभुः। विशोको ब्रह्मसम्पत्त्या विशोको ब्रह्मसम्पत्त्या विशोको ब्रह्मसम्पत्त्या सञ्छिन्नद्वैतसंशयः सञ्छिन्नद्वैतसंशयः सञ्छिन्नद्वैतसंशयः। लीनप्रकृतिनैर्गुण्यात् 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 अलिङ्गत्वादसम्भवः अलिङ्गत्वादसम्भवः अलिङ्गत्वादसम्भवः। निशम्य भगवन्मार्गम् निशम्य भगवन्मार्गम् निशम्य भगवन्मार्गम् संस्थाम् यदुकुलस्य च संस्थाम् यदुकुलस्य च संस्थाम् यदुकुलस्य च। स्वःपताय मतिम् चक्रे स्वःपताय मतिम् चक्रे स्वःपताय मतिम् चक्रे निभृतात्मा युधिष्ठिरः निभृतात्मा युधिष्ठिरः निभृतात्मा युधिष्ठिरः। पृथापि अनुश्रुत्य धनञ्जयोदितम् पृथापि अनुश्रुत्य धनञ्जयोदितम् पृथापि अनुश्रुत्य धनञ्जयोदितम् नाशम् यदूनाम् भगवद्गतिम् च ताम् नाशम् यदूनाम् भगवद्गतिम् च ताम् नाशम् यदूनाम् भगवद्गतिम् च ताम्। एकान्तभक्त्या भगवत्यधोक्षजे एकान्तभक्त्या भगवत्यधोक्षजे एकान्तभक्त्या भगवत्यधोक्षजे निवेशितात्मोपररामसंसृतेः निवेशितात्मोपररामसंसृतेः निवेशितात्मोपररामसंसृतेः। यया हरद्भुवो भारम् यया हरद्भुवो भारम् यया हरद्भुवो भारम् तां तनुं विजहावजः तां तनुं विजहावजः तां तनुं विजहावजः। कण्टकम् कण्टकेनेव कण्टकम् कण्टकेनेव कण्टकम् कण्टकेनेव द्वयम् चापीशितुः समम्। द्वयम् चापीशितुः समम्। द्वयम् चापीशितुः समम्। यथा मत्स्यादिरूपाणि। यथा मत्स्यादिरूपाणि। यथा मत्स्यादिरूपाणि। धत्ते जह्याद्यथा नटः। धत्ते जह्याद्यथा नटः। धत्ते जह्याद्यथा नटः। भूभारः क्षपितो येन। भूभारः क्षपितो येन। भूभारः क्षपितो येन। जहौ तच्च कलेवरम्। जहौ तच्च कलेवरम्। जहौ तच्च कलेवरम्। यदा मुकुन्दो भगवानिमाम् महीम्। यदा मुकुन्दो भगवानिमाम् महीम्। यदा मुकुन्दो भगवानिमाम् महीम्। जहौ स्वतन्वा श्रवणीय सत्कतः। जहौ स्वतन्वा श्रवणीय सत्कतः। जहौ स्वतन्वा श्रवणीय सत्कतः। तदा हरेव प्रतिबुद्धचेतसाम्। तदा हरेव प्रतिबुद्धचेतसाम्। तदा हरेव प्रतिबुद्धचेतसाम्। अधर्महेतुः कलिरन्ववर्तत। अधर्महेतुः कलिरन्ववर्तत। अधर्महेतुः कलिरन्ववर्तत। युधिष्ठिरस्तत्परिसर्पणम् बुधः। युधिष्ठिरस्तत्परिसर्पणम् बुधः। युधिष्ठिरस्तत्परिसर्पणम् बुधः। पुरे च राष्ट्रे च गृहे तथात्मनि। पुरे च राष्ट्रे च गृहे तथात्मनि। पुरे च राष्ट्रे च गृहे तथात्मनि। विभाव्य लोभानृत जिह्म हिंसनादि। विभाव्य लोभानृत जिह्म हिंसनादि। विभाव्य लोभानृत जिह्म हिंसनादि। अधर्मचक्रम् गमनाय पर्यधात्। अधर्मचक्रम् गमनाय पर्यधात्। अधर्मचक्रम् गमनाय पर्यधात्। स्वराट् पौत्रम् विनयिनम्। स्वराट् पौत्रम् विनयिनम्। स्वराट् पौत्रम् विनयिनम्। आत्मनः सुसमम् गुणैः। आत्मनः सुसमम् गुणैः। आत्मनः सुसमम् गुणैः। तोयनीव्याः पतिम् भूमेः। तोयनीव्याः पतिम् भूमेः। तोयनीव्याः पतिम् भूमेः। अभ्यषिञ्चद्गजाह्वये। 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 मथुरायाम् तथा वज्रम्। मथुरायाम् तथा वज्रम्। मथुरायाम् तथा वज्रम्। शूरसेनपतिम् ततः। शूरसेनपतिम् ततः। शूरसेनपतिम् ततः। प्राजापत्याम् निरूप्येष्टिम्। प्राजापत्याम् निरूप्येष्टिम्। प्राजापत्याम् निरूप्येष्टिम्। अग्नीन् अपिबदीश्वरः। अग्नीन् अपिबदीश्वरः। अग्नीन् अपिबदीश्वरः। विसृज्य तत्र तत्सर्वम्। विसृज्य तत्र तत्सर्वम्। विसृज्य तत्र तत्सर्वम्। दुकूलवलयादिकम्। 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 निर्ममो निरहङ्कारः। निर्ममो निरहङ्कारः। निर्ममो निरहङ्कारः। सञ्छिन्नाशेषबन्धनः। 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 वाचम् जुहाव मनसि। वाचम् जुहाव मनसि। वाचम् जुहाव मनसि। तत्प्राण इतरे च तम्। तत्प्राण इतरे च तम्। तत्प्राण इतरे च तम्। मृत्यावपानम् सोत्सर्गम्। मृत्यावपानम् सोत्सर्गम्। मृत्यावपानम् सोत्सर्गम्। तम् पञ्चत्वे ह्यजोहवीत्। तम् पञ्चत्वे ह्यजोहवीत्। तम् पञ्चत्वे ह्यजोहवीत्। त्रित्वे हुत्वात पञ्चत्वम्। त्रित्वे हुत्वात पञ्चत्वम्। त्रित्वे हुत्वात पञ्चत्वम्। तच्चैकत्वे जुहून्मुनिः। तच्चैकत्वे जुहून्मुनिः। तच्चैकत्वे जुहून्मुनिः। सर्वम् आत्मन्यजुहवीत्। सर्वम् आत्मन्यजुहवीत्। सर्वम् आत्मन्यजुहवीत्। ब्रह्मण्यात्मानमव्यये। ब्रह्मण्यात्मानमव्यये ब्रह्मण्यात्मानमव्यये। चीरवासा निराहारो चीरवासा निराहारो चीरवासा निराहारो बद्धवाङ्मुक्तमूर्धजः बद्धवाङ्मुक्तमूर्धजः बद्धवाङ्मुक्तमूर्धजः। दर्शयन् आत्मनो रूपम् दर्शयन् आत्मनो रूपम् दर्शयन् आत्मनो रूपम् जडोन्मत्तपिशाचवत् जडोन्मत्तपिशाचवत् जडोन्मत्तपिशाचवत्। अनपेक्षमाणो निरगात् अनपेक्षमाणो निरगात् अनपेक्षमाणो निरगात्। अशृण्वन् बधिरो यथा अशृण्वन् बधिरो यथा अशृण्वन् बधिरो यथा। उदीचीं प्रविवेशाशाम् उदीचीं प्रविवेशाशाम् उदीचीं प्रविवेशाशाम्। गतपूर्वां महात्मभिः गतपूर्वां महात्मभिः गतपूर्वां महात्मभिः। हृदि ब्रह्म परं ध्यायन् हृदि ब्रह्म परं ध्यायन् हृदि ब्रह्म परं ध्यायन्। नावर्तेत यतो गतः नावर्तेत यतो गतः नावर्तेत यतो गतः। सर्वे तमनुनिर्जग्मुः सर्वे तमनुनिर्जग्मुः सर्वे तमनुनिर्जग्मुः। भ्रातरः कृतनिश्चयाः भ्रातरः कृतनिश्चयाः भ्रातरः कृतनिश्चयाः। कलिना धर्ममित्रेण कलिना धर्ममित्रेण कलिना धर्ममित्रेण। दृष्ट्वा स्पृष्टाः प्रजा भुवि दृष्ट्वा स्पृष्टाः प्रजा भुवि दृष्ट्वा स्पृष्टाः प्रजा भुवि। ते साधुकृत सर्वार्था ते साधुकृत सर्वार्था ते साधुकृत सर्वार्था। ज्ञात्वात्यन्तिकमात्मनः ज्ञात्वात्यन्तिकमात्मनः ज्ञात्वात्यन्तिकमात्मनः। मनसा धारयामासुः मनसा धारयामासुः मनसा धारयामासुः। वैकुण्ठचरणाम्बुजम् वैकुण्ठचरणाम्बुजम् वैकुण्ठचरणाम्बुजम्। तद्ध्यानोद्रिक्तया भक्त्या तद्ध्यानोद्रिक्तया भक्त्या तद्ध्यानोद्रिक्तया भक्त्या। विशुद्धदिशणाः परे विशुद्धदिशणाः परे विशुद्धदिशणाः परे। तस्मिन्नारायणपदे तस्मिन्नारायणपदे तस्मिन्नारायणपदे। एकान्तमतयो गतिम् एकान्तमतयो गतिम् एकान्तमतयो गतिम्। अवापुर्दुरवापां ते अवापुर्दुरवापां ते अवापुर्दुरवापां ते। असद्भिः विषयात्मभिः असद्भिः विषयात्मभिः असद्भिः विषयात्मभिः। विधूतकल्मषास्थाने विधूतकल्मषास्थाने विधूतकल्मषास्थाने। विरजेनात्मनैव हि विरजेनात्मनैव हि विरजेनात्मनैव हि। विदुरोऽपि परित्यज्य विदुरोऽपि परित्यज्य विदुरोऽपि परित्यज्य। प्रभासे देहमात्मवान् प्रभासे देहमात्मवान् प्रभासे देहमात्मवान्। कृष्णावेशेन तच्चित्तः कृष्णावेशेन तच्चित्तः कृष्णावेशेन तच्चित्तः। पितृभिः स्वक्षयं ययौ पितृभिः स्वक्षयं ययौ पितृभिः स्वक्षयं ययौ। द्रौपदी च तदा ज्ञाय द्रौपदी च तदा ज्ञाय द्रौपदी च तदा ज्ञाय। पतीनाम् अनपेक्षताम् पतीनाम् अनपेक्षताम् पतीनाम् अनपेक्षताम्। वासुदेवे भगवती वासुदेवे भगवती वासुदेवे भगवती। ह्येकान्तमतिरापतम् ह्येकान्तमतिरापतम् ह्येकान्तमतिरापतम्। यश्रद्धयैतद्भगवत्प्रियाणाम् यश्रद्धयैतद्भगवत्प्रियाणाम्। यः श्रद्धयैतद्भगवत्प्रियाणाम् पाण्डोः इति सम्प्रयाणम्। पाण्डोः इति सम्प्रयाणम्। पाण्डोः इति सम्प्रयाणम्। शृणोत्यलम् स्वस्त्ययनम् पवित्रम्। शृणोत्यलम् स्वस्त्ययनम् पवित्रम्। शृणोत्यलम् स्वस्त्ययनम् पवित्रम्। लब्ध्वा हरौ भक्तिमुपैति सिद्धिम्। लब्ध्वा हरौ भक्तिमुपैति सिद्धिम्। लब्ध्वा हरौ भक्तिमुपैति सिद्धिम्। इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् प्रथमस्कन्धे पञ्चदशोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणम्। गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।